हरिः ओम्। नमः सर्वेभ्यः। भाषापाकः तृतीयः इत्यस्य अध्ययनार्थं प्रारभ्यमाणे अस्मिन् वर्गे समेषां सहार्दं सविनयं स्वागतम्। अद्य अस्य वर्गस्य प्रथमः पाठः मङ्गलाचरणेन प्रारभामहे। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। वर्गस्य प्रारम्भात् विषयस्य अध्ययनात् पूर्वं केचन अंशाः अत्र आदौ मया पीठिकारूपेण वक्तव्याः। तत्र संस्कृतभारत्याः भाषापाकः तृतीयः इति पुस्तकम् अधिकृत्य संस्कृतव्याकरणस्य अध्ययनार्थम् अयं वर्गः प्रारब्धः अस्ति। अस्मिन् पुस्तके आहत्य उपशतं लेखाः वर्तन्ते। एतेषां सर्वेषाम् अपि लेखानां चिन्तनं तदनुषङ्गेन केषाञ्चन अन्येषाम् अपि विषयाणाम् अध्ययनम् अस्मिन् वर्गे अस्माभिः करिष्यते। पुस्तके विद्यमानाः लेखाः तु स्वाध्यायरूपेण एव पठनीयाः। तत्र तेषां साक्षात् पठनम् अत्र वर्गे न भविष्यति। यदि तत्रस्थान् विषयान् स्वीकृत्य वर्गादनन्तरं केचन प्रश्नाः जायन्ते, केचन प्रश्नाः सन्ति, तर्हि अस्माकं वाट्साप् गणे अवश्यं प्रष्टुं शक्यन्ते। अस्मिन् वर्गे प्रायेण सम्पूर्णरूपेण संस्कृतेन एव पाठयिष्यामि। कुत्रचित् अधिकं स्पष्टीकरणम् आवश्यकं चेत् शब्दस्य अर्थः न स्पष्टः, किञ्चित् आङ्ग्लभाषया वक्तव्यमस्ति चेत् आङ्ग्लभाषायाः प्रयोगं कृत्वा वदिष्यामि, परन्तु प्रायेण संस्कृतेनैव ब्रूमः। वर्गस्य विषये काश्चन मुख्याः सूचनाः। सर्वप्रथमं तु वेबकैम सम्पूर्णरूपेण स्विच्ड ऑफ भवेत्, माइक्रोफोन अपि सम्पूर्णरूपेण म्यूट भवेत्। You will not be allowed to switch on your microphone or your webcam under any circumstances. अत्र वर्गे 1 घण्टा यावत् पाठनं भविष्यति। पाठनकाले केचन विषयाः मम मनसि वर्तन्ते, तेषां सम्यक् रूपेण स्पष्टीकरणं मया दातव्यमस्ति। लघवः लघवः बहवः बिन्दवः तत्र सन्ति, अतः पाठनसमये प्रश्नाः न भवेयुः। Please do not unmute and disturb the flow of teaching. Please do not ask your questions on chat. ये केऽपि प्रश्नाः सन्ति, स्वस्य सकाशे एव तेषां लेखनं कृत्वा तत्रैव स्थापयन्तु। वर्गादनन्तरं 15 निमेषाः यावत् प्रश्नोत्तराणां समयः अपि भविष्यति। तस्मिन् काले एते सर्वे प्रश्नाः अवश्यं प्रष्टुं शक्यन्ते। तत्र भाषापाकः तृतीयः इत्यस्मिन् पुस्तके भाषापाकः द्वितीयः इति पुस्तकसदृशम् एव बहवः नूतनाः केचन क्लिष्टाः विषयाः सन्ति। एतेषां सर्वेषामपि सम्यक् अवगमनं पाठनसमये वर्गे न भवति चेत् तत्र चिन्ता मास्तु, तन्न दोषाय। वर्गादनन्तरं पुनः ध्वनिमुद्रणम् एकवारं द्विवारं वा श्रुत्वा यत्किमपि वर्गस्य अध्ययने वर्गस्य श्रवणसमये न ज्ञातं तस्य पुनः अवगमनम् अध्ययनम् अवश्यं कर्तुं शक्यते। प्रश्नाः तु अवश्यं वाट्साप् गणे भवितुम् अर्हन्ति एव। तत्र वर्गस्य विषये किञ्चित् अन्यत् अपि वक्तुम् इच्छामि। तत्र संस्कृतभारत्याः पक्षतः भाषापाक तृतीयभागस्य परीक्षायाः विषये अधुना कापि योजना नास्ति इति सन्देशः प्रेषितः वर्तते। प्रायेण सर्वैः पठितः स्यात्। अतः अस्मिन् वर्गे अस्माकम् अध्यापनं च मुख्यरूपेण ज्ञानवर्धनार्थं भविष्यति, परीक्षायाः कृते न भविष्यति। अतः यत्र आवश्यकं तत्र लेखे ये केऽपि विषयाः सन्ति तेषाम् अनुषङ्गेन अन्येऽपि केचन नूतनाः विषयाः मया पाठयिष्यन्ते। शनैः शनैः गच्छामः, कापि त्वरा नास्ति। प्रत्येकं सप्ताहे प्रतिसप्ताहम् एकः वर्गः अस्मिन्नेव समये भविष्यति। प्रत्येकस्मिन् वर्गे त्रयाणां
चतुर्णां पञ्चानां वा लेखानाम् अध्ययनं कुर्मः। युष्माकं पुस्तके आहत्य उपशतं 98 लेखाः वर्तन्ते। शनैः शनैः गच्छामः। प्रायेण 6 मासाः 7 मासाः वा आवश्यकाः। अस्मिन् काले यदि संस्कृतभारत्याः पक्षतः भाषापाकः तृतीयः इति पुस्तकं स्वीकृत्य परीक्षायाः उद्घोषणा भविष्यति तर्हि अवश्यं परीक्षायाः पूर्वं वयं वर्गस्य पुस्तकस्य सम्यक् रूपेण अध्ययनं समापयामः। परन्तु तादृशी सूचना यावत् न वर्तते तावन्तं कालं प्रतिसप्ताहम् एकः वर्गः भविष्यति। So instead of rushing through the course, I would like to go slow. I would like to share as much information as possible related to the topics that are discussed in the book. People can take their time to revise every week and then come prepared for the next sessions. अतः शनैः शनैः प्रत्येकं सप्ताहे एकं वर्गं स्वीकृत्य अग्रे सरामः। तत्र पुस्तके विद्यमानानां लेखानां विषये आदौ किञ्चित् स्पष्टीकरोमि, तदनन्तरम् अध्ययनं प्रारभामहे। भाषापाकः द्वितीयः इत्यत्र तु भिन्नानां विषयाणां लेखाः एकत्र रूपेणैव स्थापिताः आसन्। तत्र पृथक् पृथक् विषयाः प्रकरणानि नैव आसन्। परन्तु अत्र भाषापाकः तृतीयः इत्यस्मिन् पुस्तके आचार्यैः विषयाणां 5 प्रकरणेषु निबद्धनं कृतमस्ति। आदौ सुबन्तचिन्तनं, तत्र 38 अध्यायाः, तदनन्तरं विभक्तिचिन्तनं, तत्र 14 अध्यायाः। अनेन क्रमेण सुबन्तचिन्तनं, विभक्तिचिन्तनं, धातुचिन्तनं, कृत्प्रत्ययचिन्तनं, समासचिन्तनम् इति 5 प्रकरणानि तत्र सन्ति। अतः बहु उत्तमरूपेण लेखानां प्रकरणेषु निबद्धनं कृतम् अस्ति। अतः अस्य पुस्तकस्य अध्ययनं क्रमेणैव कुर्मः। तत्र मया अधिकं किमपि कार्यं नैव करणीयं। क्रमेणैव आदौ प्रथमः लेखः, द्वितीयः लेखः, तृतीयः लेखः इति क्रमेणैव सम्पूर्णस्य पुस्तकस्य अध्ययनम् अस्माभिः करिष्यते। पुस्तके विद्यमानः प्रथमः लेखः 203 इति तस्य संख्या अस्ति। 3200तमः पाठः। 203, 204, 205 इति सर्वं कृत्वा अन्ते 300 इति अन्तिमस्य लेखस्य संख्या वर्तते। एतेषां सर्वेषां a total of 98 lessons are there. एतेषां सर्वेषां क्रमेण अध्ययनं कुर्मः। अतः अद्यतनवर्गे सुबन्तचिन्तनम् इति प्रथमं प्रकरणं प्रारभामहे। 38 chapters are there. अतः प्रायेण मासद्वयम् आवश्यकं। तदनन्तरं द्वितीयं प्रकरणं, तदनन्तरं तृतीयं प्रकरणम् इति क्रमेण वयम् अग्रे सरामः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः प्रथमः लेखः, अस्य लेखस्य संख्या 3200 इति। अस्मिन् लेखे बहु प्रसिद्धः शब्दः शाला इति शब्दं स्वीकृत्य अस्य शब्दस्य विषये, तस्य अर्थानां विषये, तस्य व्युत्पत्तयः काः सन्ति इत्यस्मिन् विषये महती चर्चा कृता अस्ति। तत्र अस्माभिः प्राचुर्येण उपयुज्यमानः अर्थः विद्यालयम् इत्येव, परन्तु तस्मात् पूर्वं किञ्चित् अधिकं तत्र ज्ञातव्यम्। शाला इति शब्दः प्रामुख्येण संस्कृतवाङ्मये सभागृहं, भवनं, वास्तुः, अ हौस् इत्यस्मिन् अर्थे प्रयुज्यते। तत्र अमरकोशे अपि पङ्क्ति वर्तते, वासः कुटी द्वयो शाला सभा संजवनं त्विदम्। वासः, कुटी, शाला तथा सभा इति 4 पर्यायशब्दाः तत्र सन्ति। संजवनम् इति किञ्चित् भिन्नरूपेण तत्र शब्दः स्थापितः अस्ति, तत् त्यजामः। परन्तु वासः, कुटी, शाला, सभा इति 4 शब्दाः। अतः गृहम् इति सामान्यरूपेण तत्र अर्थः। अस्माभिः अपि तस्मिन् अर्थे अयं शब्दः बहुवारं प्रयुज्यते। पाकशाला इत्युक्ते पाकगृहं, भोजनशाला, युद्धशाला, गोशाला, शस्त्रशाला
इति बहवः प्रचलिताः शब्दाः सन्ति। केवलं गृहम् इत्येव न, अपि तु गृहस्य एकः अंशः, अ पार्ट ऑफ द हाउस, प्रकोष्ठः इति वक्तुं शक्यते। अतः भवन एकदेशम्, एकदेशम् इत्युक्ते एकः अंशः, एकः अवयवः, भवनस्य एकः अवयवः इत्युक्ते प्रकोष्ठः। अस्मिन् अर्थे अपि शाला शब्दः कुत्रचित् साहित्ये प्रयुक्तः अस्ति। यथा शिशुपालवधे अयं प्रयोगः दृश्यते, गृहैः विशालैः अपि भूरिशालैः। भूरि प्राचुर्येण अनेकाः शालैः, अनेकाः शालाः इत्युक्ते अनेकाः प्रकोष्ठाः येषु गृहेषु वर्तन्ते, तादृशाः विशालाः गृहाः इति तत्र आशयः। अतः गृहैः विशालैः अपि भूरिशालैः। भूरयः अनेकाः, शालाः इत्युक्ते प्रकोष्ठाः यत्र वर्तन्ते तत् भूरिशालं गृहम् इति अत्र व्युत्पत्तिः, इति अत्र वृत्तिः दीयते। अयं तु शाला शब्दस्य प्रथमः अर्थः। इतोपि कश्चन विशेषः अर्थः अस्य शब्दस्य भाषायाम् अस्ति। वृक्षस्य मुख्या शाखा, अ मेन ब्रांच ऑफ द ट्री इत्यस्य निर्देशः अपि शाला इति शब्देन क्रियते। तत्र अस्मिन् सन्दर्भे अमरकोशे पंक्तिः वर्तते, समे शाखालते स्कन्धशाखाशाले शिफाजटे। तत्र अस्यां पंक्तौ वृक्षस्य त्रयाणाम् अवयवानां नामानि दत्तानि सन्ति। शाखा तथा लता, द फर्स्ट टू वर्ड्स, शाखा तथा लता, एतौ द्वौ शब्दौ स्मॉल ब्रांच, लघ्वी शाखा, अ स्मॉल ब्रांच ऑफ द ट्री इत्यस्य निर्देशार्थं प्रयुज्यते। तदनन्तरं विद्यमानौ द्वौ शब्दौ स्कन्धशाखा तथा शाला, स्कन्धशाखा तथा शाला इति द्वौ शब्दौ मुख्या शाखा, द मेन ब्रांच ऑफ द ट्री विच इज डायरेक्टली कनेक्टेड टू द स्टेम, तस्याः निर्देशार्थं प्रयुज्यते। तदनन्तरं विद्यमानौ द्वौ शब्दौ शिफा तथा जटा, एतौ द्वौ शब्दौ रूट्स, वृक्षस्य मूलम् इत्यस्मिन् अर्थे प्रयुज्यते। अनेन प्रकारेण अत्र अमरकोशस्य अस्यां पंक्तौ 6 शब्दाः दत्ताः सन्ति। अस्माकम् अध्ययनार्थं स्कन्धशाखा तथा शाला इति शब्दद्वयम् आवश्यकम्। स्कन्धशाखा नो चेत् शाला, उभयोः अपि शब्दयोः मेन ब्रांच, मुख्या शाखा इति अर्थः। अतः इदानीम् अस्माभिः किं दृष्टं? शाला इति शब्दस्य के अर्थाः? गृहं, नो चेत् गृहस्य प्रकोष्ठः, नो चेत् वृक्षस्य मुख्या शाखा इति त्रयः अर्थाः तत्र सन्ति। मेदिनीकोशे एते त्रयः अपि अर्थाः क्रमेण प्रतिपादिताः वर्तन्ते। शाला नाम किं? द्रुस्कन्धशाखा, द्रु इत्युक्ते तरुः, वृक्षः, तस्य स्कन्धशाखा, मुख्या शाखा, द्रुस्कन्धशाखा, गृह तथा गेह एकदेश। गेह इत्युक्ते अपि गृहम् इत्येव, अतः गृहं, नो चेत् तस्य एकदेशः, प्रकोष्ठः, नो चेत् स्कन्धशाखा इत्येतेषु त्रिषु अर्थेषु शाला इति शब्दः भाषायां संस्कृतव्याकरणे प्राचुर्येण प्रयुक्तः अस्ति। अस्माभिः तु यथा मया पूर्वमुक्तं, विद्यालयः इत्यस्मिन् अर्थे अस्य शब्दस्य प्राचुर्येण प्रयोगः क्रियते। अयं प्रयोगः केवलम् आधुनिककाले एव प्रसिद्धिं प्राप्तवान् इति युष्माकं पुस्तके निर्देशः अस्ति। एतादृशः प्रयोगः अपि प्रामुख्येन दक्षिणभारते प्रयुज्यते स्म। इदानीं तु सम्पूर्णे भारतवर्षे अस्य प्रयोगः विद्यालयः इत्यस्मिन् अर्थे अवश्यं भवति, परन्तु प्रामुख्येन ओरिजिनेटेड फ्रॉम दक्षिणभारते तस्य निर्माणं, तस्य प्रयोगस्य प्रारम्भः जातः इति आशयः। अत्रापि आलय इति शब्दः अस्ति, अतः अयं नूतनः अर्थः न। यथा भोजनशाला, युद्धशाला, गोशाला, तथैव विद्याशाला
पाठशाला इति वक्तुं शक्यते। अतः सामान्यरूपेण गृहम् इत्यस्मिन् अर्थे एव विद्यालयः इति शब्दः अपि अस्माभिः भाषायां प्रयोक्तुं शक्यते इति अत्र आशयः। तर्हि एते मुख्याः त्रयः अर्थाः। गृहं, विद्यालयः इति शब्दः अपि तस्मिन्नेव अर्थे, गृहस्य कश्चन प्रकोष्ठः तथा च वृक्षस्य मुख्या शाखा इति त्रयः अर्थाः। एतत् सर्वम् उक्त्वा युष्माकं पुस्तके अग्रे शाला इति शब्दस्य भिन्नाः व्युत्पत्तयः दत्ताः सन्ति। किं नाम व्युत्पत्तिः? सर्वैः ज्ञायते, परन्तु प्रथमः पाठः, प्रथमः वर्गः अस्ति, अतः एकवारं स्मारयामि, स्पष्टीकरोमि। किं नाम व्युत्पत्तिः इति चेत् कस्यापि शब्दस्य प्रकृतिः नो चेत् मूलः धातुः तथा च तस्मात् प्रत्ययं योजयित्वा कथं निर्माणं भवति इत्यस्य चिन्तनम् इति व्युत्पत्तिः नाम्ना ज्ञायते। अतः शाला इति शब्दः कथं सिद्ध्यति, तत्र कः धातुः, कः प्रत्ययः इति सर्वं यत् चिन्तनमस्ति तत् शाला शब्दस्य व्युत्पत्तयः इति नाम्ना अस्माभिः स्वीक्रियते। तत्र पुस्तके बहवः व्युत्पत्तयः दत्ताः सन्ति। शल इति धातुः अस्ति, भ्वादिगणे शलगतौ इति धातुः वर्तते। तत्र अस्मात् धातोः घञ् इति प्रत्ययः क्रियते। अधिकरणे घञ् प्रत्ययः हलश्च इति सूत्रेण क्रियते। शलन्ति इत्युक्ते गच्छन्ति जनाः अत्र। कुत्र गच्छन्ति जनाः? तस्य स्थानस्य निर्देशं कर्तुम् अधिकरणे घञ् प्रत्ययः क्रियते। शल प्लस् घय उपधावृद्धिं कृत्वा शाल इति शब्दः तत्र सिद्ध्यति। स्त्रीत्वे अजाद्यतष्टाप् इति टाप् शाला इति शब्दः सिद्ध्यति। शलन्ति जनाः अत्र, सा शाला इति एका व्युत्पत्तिः। परन्तु इयं व्युत्पत्तिः ब्राञ्च् इत्यस्मिन् अर्थे प्रयोक्तुं न शक्यते। अतः तदर्थम् अन्या व्युत्पत्तिः तत्र अस्ति। शल इति भ्वादिगणे चलनसंवरणयोः, चलन टु गो, संवरण टु कवर् इत्यस्मिन् अर्थे अपि कश्चन धातुः वर्तते। अस्मात् धातोः ण इति प्रत्ययः क्रियते। ज्वलिति कसन्तेभ्यो णः इत्यत्र विद्यमाने ज्वलादिगणे अत्र शल इति धातुः अस्ति, तत्र ण इति प्रत्ययः स्वीक्रियते। अतः शलति इत्युक्ते चलति, अग्रे गच्छति, अग्रे सरति, तथा च संवृणोति नो चेत् आच्छादयति। The main branch typically covers a significant amount of land, gives shade. अतः आच्छादयति, अग्रे सरति इत्यस्मिन् अर्थे तत्र ण इति प्रत्ययः दीयते। शल प्लस् ण उपधावृद्धिं कृत्वा शाल अजाद्यतष्टाप् इति टाप् शाला इति शब्दः तत्र सिद्ध्यति। अतः वृक्षस्य शाखा इत्यस्मिन् अर्थे इयं व्युत्पत्तिः साधुत्वं प्राप्नोति। तत्र अन्यापि एका तृतीया व्युत्पत्तिः दीयते। सामान्यरूपेण विद्यालयः इत्येतम् अर्थं स्पष्टीकर्तुं समर्थयितुम् इयं तृतीया व्युत्पत्तिः तत्र अस्ति। तत्र मूलः शो इति दिवादिगणस्य धातुः। तनूकरणे टु एक्स्पाण्ड्, टु ऑब्टेन, टु स्प्रेड्, टु इन्क्रीज इति अर्थः। तत्र शो इत्यस्मात् धातोः शन्ति कार्याणि अत्र। The place where the things get done or your knowledge expands or you obtain some kind of information, कथञ्चित् तत्र समाधानं कर्तव्यम्। अतः तत्र शन्ति कार्याणि अत्र, अस्मिन् अर्थे, अस्मिन् सन्दर्भे शो इत्यस्मात् दैवादिकात् उणादयो बहुलम् इति सूत्रेण कालन् नो चेत् लन् इति कश्चन प्रत्ययः दीयते। तत्र अष्टाध्याय्यां विद्यमानः प्रत्ययः अयं नास्ति, उणादिपाठे विद्यमानः प्रत्ययः अपि नास्ति, परन्तु बहुलम् इत्यनेन तत्र कथञ्चित् कालन् नो चेत् लन् इति प्रत्ययः दीयते।
सो येन केन प्रकारेण तत्र व्युत्पत्तिः नो चेत् शब्दसिद्धिः कर्तव्या। अतः शो इत्यस्मात् धातोः कालन् नो चेत् लन् इति प्रत्यये कृते शाल इति शब्दः, पुनरेकवारम् अजाद्यतष्टाप् इति टाप् प्रत्यये कृते शाला इति स्त्रीत्वे शब्दः सिद्ध्यति। अतः जनाः यत्र ज्ञानं विद्यां सम्पादयन्ति, विद्यालयः पाठशाला इत्यस्मिन् अर्थे इयं व्युत्पत्तिः जनैः पण्डितैः संस्कृतस्य छात्रैः स्वीकृता अस्ति। अस्मिन्नेव सन्दर्भे लस्य इत्यस्मिन् सूत्रे कैयटेन, कश्चन महान् वैयाकरणः कैयटः इति 11th सेञ्चुरी, कैयटेन शामामलेभ्यः औणादिकः ल प्रत्ययः इति कश्चन ल इति प्रत्ययः दत्तः अस्ति। अतः अस्माभिः अत्र कालम् इति प्रत्ययः दृष्टः, लन् इति प्रत्ययः दृष्टः, कैयटेन तत्र ल इति प्रत्ययः दत्तः अस्ति। तेनापि अनेन प्रत्ययेन शाला माला मल्ल इत्येतेषां सिद्धिः दीयते। अतः भिन्नैः प्रकारैः भिन्नानां प्रत्ययानाम् आधारेण इयं सिद्धिः भवितुम् अर्हति। तदेव न अपितु धातुपाठे विद्यमानं डलयोः अभेदं स्वीकृत्य, रिवाइंड बैक भाषापाकः टू डकार लकारयोः भेदेन वकार बकारयोः भेदेन धातवः तत्र स्थापिताः सन्ति इति भाषापाकः द्वितीयः इत्यस्मिन् वर्गे अस्माभिः दृष्टम्। तेनैव प्रकारेण तस्यैव साहाय्यं स्वीकृत्य डलयोः भेदेन अपि शाला शब्दस्य काचित् व्युत्पत्तिः दीयते। तत्र षाड इति धातुः अस्ति, षाडृ इति औपदेशिकं रूपं, षाड इति धातुः, अयं भ्वादिगणस्थः धातुः। तत्र अस्मिन् धातौ विद्यमानः डकारः लकारस्यापि ग्रहणं करोति, डलयोः अभेदः। अतः ईड ईल ईळ इति त्रयः धातवः एकेनैव प्रकारेण निर्दिष्टाः सन्ति। तथैव षाड शाल इति धातुद्वयमपि अस्ति, परन्तु केवलं षाड इति निर्देशः इति स्वीकृत्य, अतश्च शाल इति पृथक् धातुः अस्ति इति स्वीकृत्य तत्र शाल्यते इत्यस्मिन् अर्थे कर्मणि अप्रत्ययः, तत्र पुनरेकवारम् अजाद्यतष्टाप् इति टाप् प्रत्यये कृते शाला इति शब्दः सिद्ध्यति। अतः शाल प्लस् अ प्लस् टाप् इति शाला इति शब्दः अत्र सिद्ध्यति। अस्मिन् सन्दर्भे युधिष्ठिरमीमांसकेन कः निर्देशः कृतः अस्ति? समानार्थकौ उभयथा वर्णविशिष्टौ स्वतन्त्रौ धातु अवगन्तव्यौ। इत्युक्ते यद्यपि षाड इति एकः धातुः अस्ति, तथापि तस्मिन्नेव अर्थे अर्थभेदः नास्ति, तस्मिन्नेव अर्थे उभयथा वर्णविशिष्ट ड एंड ल ब एंड व उभयथा वर्णविशिष्ट स्वतन्त्रः भिन्नः धातुः अस्ति। अतः द्वौ धातुः स्तः इति प्राचीने काशकृत्स्नपाठे अपि ईड ईल इति उभौ धातु पठ्येते. So some other dhatu pathas, Panini's dhatu patha only has a shada, but other dhatu pathas have dhatus like ida and ila, which actually certify the dakara lakara abheda इति अत्र युधिष्ठिरमीमांसकस्य मतं वर्तते। प्राचीने काले एतादृशाः धातवः धातुपाठ्ये पृथग्रूपेण आसन्, परन्तु शनैः शनैः लाघवार्थं तयोः अभेदम् अङ्गीकृत्य एकः एव धातुः तत्र अवशिष्टः, अपरस्य धातोः कथञ्चित् निष्कासनं कथञ्चित् लोपः अभवत्, परन्तु सः धातुः तत्रैव अस्ति इति अत्र स्वीकर्तव्यम् इति आशयः। अनेन प्रकारेण शाला इति शब्दस्य बहवः व्युत्पत्तयः सन्ति। एतासु सर्वासु अपि व्युत्पत्तिषु उचिता व्युत्पत्तिः का, which is the most correct one इति पृच्छामश्चेत् तत्र एकमेव उत्तरं दीयते, सर्वदेव नमस्कारः केशवं प्रति गच्छति।
केनैव मार्गेण शब्दस्य सिद्धिं कर्तुम् इच्छामश्चेत् अन्ते तु शाला इत्येव शब्दः अस्माभिः साधनीयः। अतः भिन्नाः व्युत्पत्तयः भिन्नानाम् अर्थानां प्रकटीकरणं कुर्वन्ति इति मत्वा तासां मध्ये भेदः नाङ्गीक्रियते। One vyutpatti will show one meaning, other will show another meaning. अतः अत्र व्युत्पत्ति बाहुल्यात् अर्थविस्तरः सम्पद्यते। एकया वृत्त्या अपरस्याः वृत्त्याः बाधः न भवति। तत्र अनेकाः वृत्तयः सन्ति चेत् कोऽपि दोषः न प्रवर्तते। उपायस्य उपायांतर अदूषकत्वम्. One solution does not nullify or make void the another solution. There can be multiple solutions to a problem. So upayasya upayantara adushakatvam iti nyayah atra angीक्रियते. अतः साम्प्रतम् अस्माकं सर्वमपि प्रमाणम् इति बोध्यम् इति अस्मिन् सन्दर्भे कृदन्तरूपमालायां स्पष्टीकृतमस्ति। सर्वाः अपि एताः चतस्रः व्युत्पत्तयः प्रामाणिकाः एव स्वीकर्तव्याः इति अत्र आशयः। अत्रैव भवतां पुस्तके विद्यमानः 3,200तमः पाठः समाप्तः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 4,200तमः पाठः अन्तर् तथा अन्त इति शब्दद्वयं स्वीकृत्य एतयोः शब्दयोः अर्थं स्पष्टीकरोति। तत्र आदौ अन्तर् इति शब्दं स्वीकुर्मः। अन्तर् इति संस्कृतभाषायां विद्यमानं रेफान्तम् अव्ययम्। तत्र सर्वैः ज्ञायते खरवसानयोर्विसर्जनीयः इति सूत्रेण खर्वर्णे परे अवसाने परे विसर्गादेशः भवति रेफस्य अन्तः इति शब्दः सिद्ध्यति। अन्तर् इति मूलं प्रातिपदिकं, मध्ये इति तस्य अर्थः, अन्तर्भागे इति तस्य अर्थः। अधिकरणे अर्थे एव अयं शब्दः प्रयुज्यते। सो दिस् इस् इम्पोर्टेण्ट्। अन्तर् इत्यस्य अर्थः मध्यम् इति नास्ति, मध्ये। अधिकरणम् अपि तत्रैव संस्थापितम्। अधिकरणे अर्थे अयं शब्दः प्रयुज्यते। मध्ये अन्तर्भागे इति तत्र अस्य अर्थः अस्ति। यथा साधुः वनस्य अन्तः तपति, नाट् अन्ते, अन्तः तपति। अन्तः इति अव्ययमस्ति, अतः तत्र अन्तः अन्तौ अन्ताः इति किमपि न भवति। अन्तः इत्युक्ते मध्ये। सो सप्तमी इस् एम्बेडेड् इन् द वर्ड्। साधुः वनस्य अन्तः तपति, छात्राः प्रकोष्ठस्य अन्तः पठन्ति इति उदाहरणानि। अयम् अन्तर् इति शब्दः शौण्डादिगणे अपि स्वीकृतः अस्ति। किं नाम शौण्डादिगणः? सप्तमी तत्पुरुषसमासस्य कृते सप्तमी शौण्डैः इति सूत्रम् आचार्यैः पाठितं वर्तते। शौण्डादिगणे विद्यमानाः ये शब्दाः, ते शब्दाः सप्तम्यन्तेन पदेन सह समस्यन्ते, तत्र सप्तमी तत्पुरुषसमासः सिद्ध्यति। धूर्तः, कितवः, प्रवीणः इत्येतानि तत्र अस्य गणस्य शब्दानाम् उदाहरणानि। अतः सप्तमी शौण्डैः इत्यस्मिन् सूत्रे निर्दिष्टे शौण्डादिगणे अन्तर् इति शब्दः अपि पाठ्यते। अतः अयं शब्दः सामान्यरूपेण सप्तमी तत्पुरुषसमासे प्रयुज्यते। वने अन्तः, वनान्तः इति तत्र रूपं सिद्ध्यति। वनमध्ये इति अर्थः, वनान्तः इति प्रयोगः तत्र सिद्ध्यति। सम्बन्धविवक्षा अस्ति चेत् षष्ठी तत्पुरुषसमासः अपि साधु एव। वनस्य अन्तः वनान्तः, इन्सैड् द फारेस्ट्, मध्ये इत्येव अर्थः। अतः वनान्तः इति शब्दस्य वने अन्तः वनान्तः, वनस्य अन्तः वनान्तः उभयथा तत्र समासविग्रहः भवितुम् अर्हति। इति सर्वमुक्त्वा तदनन्तरम् अन्तर्गृहम् इति शब्दः तत्र युष्माकं पुस्तके स्वीकृतः अस्ति। अस्य शब्दस्य विषये किञ्चित् विवरणं दीयते। अन्तर्गृहम्
इति शब्दस्य इदं समस्तपदम् अस्य द्वाभ्यां प्रकाराभ्यां व्युत्पत्तिः भवितुम् अर्हति। तत्र गृहे इत्यस्मिन् अर्थे इन्सैड् द हाउस इत्यस्मिन् अर्थे अव्ययीभावसमासः सम्भवति। अव्ययं विभक्ति समीप समृद्ध्यर्थ इति सूत्रेण अस्मिन् सूत्रे विभक्ति इति शब्दः अस्ति। अतः विभक्त्यर्थे in order to indicate the meaning of a particular vibhakti अव्ययीभावसमासः विशिष्टैः अव्ययैः सह भवितुम् अर्हति। अतः गृहे इति सप्तमी विभक्तिः तस्याः अर्थं दर्शयितुम् अन्तर् इति शब्दः तत्र प्रयुज्यते। गृह इति उत्तरपदं समस्तपदं कृत्वा अन्तर्गृहम् इति शब्दः सिद्ध्यति। दिस् इस् एन् अव्ययीभावसमासेन अव्ययानां सिद्धिः भवति। So you cannot use antargruham, antargruhe, antargruhani and so on. Antargruham इत्येव वक्तव्यम्। गृहे इत्येव अंतर्गृहम् इति तत्र व्युत्पत्तिः। अंतर इति अव्ययम् अधिकरणवाची इत्युक्ते सप्तमी विभक्त्याः अर्थे अयं शब्दः प्रयुज्यते। अंतर्गृहम् इत्युक्ते इनसाइड द हाउस इति अर्थः। अस्य शब्दस्य कश्चन अन्यः अर्थः अन्येन प्रकारेण अपि दीयते। अन्तः मीन्स् मध्ये, सः शब्दः गृहम् इत्यस्य विशेषणरूपेण प्रयुज्यते। अन्तः गृहम् इत्युक्ते मध्ये स्थितं गृहम्, द इनर चेम्बर ऑफ द हाउस। गृहम् इति शब्दः गृहैकादेशः इत्यस्मिन् अर्थे अपि प्रयुज्यते। अतः अंतर्गृहम् is the inner chamber of the house where the guests or other people are usually not permitted. So अंतर्गृहम् अभ्यन्तरस्थं मध्ये स्थितं गृहम् इत्यस्मिन् अर्थे विशेषणं विशेष्येण बहुलम् इत्यनेन कर्मधारयसमासः सिद्ध्यति। अत्र अंतर इति शब्दः तद्वद्वाची इत्युक्ते तादृशं गृहम्। कीदृशं गृहम्? अन्तः विद्यमानं गृहम्। अतः तादृशं गृहम् इति विशेषणरूपेण प्रयुज्यते। मध्ये स्थितं गृहम् अन्तर्गृहम् इति आशयः। अनेनैव प्रकारेण तद्वद्वाचिनि अर्थे अन्तःपुरम्, अन्तःकरणम्, अन्तःकलहः, अन्ताराष्ट्रियः इति भिन्नाः शब्दाः अपि अवश्यं सिद्ध्यन्ति। अत्र अस्माभिः दृश्यमानः अयम् अन्तर् इति शब्दः विशिष्टेषु सन्दर्भेषु उपसर्गः इति संज्ञाम् अपि प्राप्नोति। दिस् इस् इम्पोर्टेण्ट्। सामान्यरूपेण अन्तर् इत्यस्य उपसर्गसंज्ञा नास्ति। प्र, परा, अप, सम, अनु, अव, निस्, निर्, दुस्, दुर्, वि, आङ्, नि, अधि, अपि, अति, सु, उत्, अभि, प्रति, परि, उप 22 उपसर्गाः सन्ति। परन्तु केषुचन स्थलेषु अन्तर् इति शब्दः अपि उपसर्गरूपेण स्वीक्रियते। कुत्र स्वीक्रियते इति चेत् सिद्धान्तकौमुद्याम् एकं वार्तिकं दत्तमस्ति। श्रद् अन्तरोः उपसर्गवद् वृत्तिः कुत्र? अङ् किविधि णत्वेषु उपसर्गसंज्ञा वक्तव्या। So 3 contexts have been given. अङ् इति प्रथमः सन्दर्भः। अङ् इति कश्चन कृत् प्रत्ययः अस्ति। अङ् इति प्रत्ययः यदा धातोः प्रयुज्यते तदा अन्तर् इति शब्दः उपसर्गसंज्ञकः भवति। किं प्रयोजनम् अस्ति इति चेत् अङ् इति प्रत्ययः कुत्र भवति इति चेत् आकारान्तधातुः, आतः इत्युक्ते आकारान्तधातुः उपसर्गेण सह प्रयुक्तः अस्ति चेत् अङ् इति प्रत्ययः भवति। अत्र धा इति आकारान्तधातुः अन्तर् इत्यस्य वस्तुतः उपसर्गसंज्ञा नास्ति, परन्तु अङ् प्रत्ययविधानसमये तस्य उपसर्गसंज्ञा स्वीक्रियते। अतः अत्र अङ् प्रत्ययेन कीदृशं चिन्तनं क्रियते इति चेत् उपसर्गेण सह आकारान्तधातुः अस्ति। अतः तत्र अङ् प्रत्ययस्य अवश्यं विधानं भवति। अन्तर्धा इति शब्दः सिद्ध्यति। एवमेव की विधि, की इति कश्चन अन्यः प्रत्ययः भावे प्रयुज्यते।
उपसर्गे घोः किः इति सूत्रेण पुनरेकवारं धा इत्यस्मात् धातोः उपसर्गः अस्ति चेत् की प्रत्ययः प्रयुज्यते। इदानीम् अन्तर् इति उपसर्गरूपेण स्वीक्रियते की विधौ, अतः उपसर्गस्य उपस्थितौ की इति प्रत्यये कृते अन्तर्धि इति शब्दः सिद्ध्यति। तृतीयः विषयः स्त्रीणत्व। यत्र नकारस्य नकारः कर्तव्यः तत्र अपि अन्तर् इति शब्दस्य उपसर्गसंज्ञा स्वीक्रियते। अन्तर् प्लस् नयति, तत्र अन्तर्णयति इति भवति। यथा प्र प्लस् नयति प्रणयति, परि प्लस् नयति परिणयति, एवमेव अन्तर् प्लस् नयति अन्तर्णयति इति भवति। उपसर्गादसमासेऽपि णोपदेशस्य सर्वैः ज्ञायते एव सूत्रं, तेन अत्र णत्वं भवति। अनेन प्रकारेण त्रिषु स्थलेषु अन्तर् इति अव्ययस्य उपसर्गसंज्ञा भवति। अस्यैव अव्ययस्य अन्तरपरिग्रहे इति सूत्रेण गतिसंज्ञा अपि भवति। इदानीं किञ्चित् गतिसंज्ञायाः विषये वदामि। प्रायेण बहुभिः छात्रैः अयं विषयः न ज्ञायते, अतः अत्र सम्यक् रूपेण शृण्वन्तु। तत्र प्रथमाध्यायस्य चतुर्थे पादे आदौ उपसर्गाः इति सूत्रेण, उपसर्गाः क्रियायोगे इति सूत्रेण उपसर्गसंज्ञा पाठिता वर्तते। तदनन्तरं बहूनि तत्र विद्यमानानि सूत्राणि विशिष्टानां शब्दानां गतिः इति संज्ञां कारयन्ति। So gati is a special term in grammar, not to be confused with speed or anything. Gati is a special term in grammar, just like avyaya is a special term. In the same way, gati is a special term in grammar. Vishishtanam shabdanam vishishtasu स्थितिषु गतिः इति संज्ञा भवति। अतः अस्मिन् एव सन्दर्भे, अस्मिन् एव प्रकरणे अन्तरपरिग्रहे इति किञ्चित् सूत्रं वर्तते। अनेन सूत्रेण अन्तर् इति शब्दस्य गतिसंज्ञा अपि भवति। गतिसंज्ञायाः किं प्रयोजनम् इति चेत्, गतिसंज्ञायां सत्यां तत्र अग्रे कुगतिप्रादयः इति सूत्रेण उपपदसमासः भवितुम् अर्हति। सो अलङ्कृत्य इति एकम् उदाहरणं, स्वीकृत्य अपरम् उदाहरणं। तत्र समासः कथं सम्भवति इति चेत् तत्र अलं, नो चेत् स्वी, नो चेत् नमस्कृत्य, नमस् इत्येतेषां सर्वेषां गतिसंज्ञा तत्र अस्ति। अतः गतिसंज्ञायां सत्याम् उपपदसमासः भवति। तदनन्तरं क्त्वा प्रत्ययस्य ल्यप् आदेशे कृते अन्तर्हत्य, अन्तर्भूय इति भिन्नाः शब्दाः सिद्ध्यन्ति। अतः अत्र अन्तरपरिग्रहे इति सूत्रेण अन्तर् इति शब्दस्य गतिसंज्ञा अपि कृता अस्ति। विशिष्टेषु सन्दर्भेषु अन्तर् इति शब्दस्य उपसर्गसंज्ञा अपि दीयते। उभयोः संज्ञयोः भिन्नं भिन्नं प्रयोजनं वर्तते। इति सर्वम् अस्मिन् पाठे अन्तर् इति रेफान्तस्य अव्ययस्य विषये उक्तमस्ति। तदनन्तरम् अस्मिन्नेव पाठे तत्सदृशः अन्त, नाट् अन्तर्, अन्त इति अकारान्तशब्दः अपि निर्दिष्टः अस्ति। तस्य विषये केचन बिन्दवः प्रोच्यन्ते। तत्र अन्त इति कश्चन अकारान्तपुल्लिङ्गः शब्दः, नपुंसकलिङ्गे अपि तस्य प्रयोगः भवति। अस्य शब्दस्यापि प्रथमैकवचनम् अन्तः इत्येव। अन्तर् इत्यस्यापि दृश्यरूपम् अन्तः इति। अत्रापि अन्त इति अकारान्तपुल्लिङ्गशब्दः बालशब्दसदृशानि रूपाणि, अतः अन्तः इत्येव। परन्तु तत्र अन्त इति अकारान्तः यः शब्दः, तस्य कः अर्थः इति चेत् मरणं, नाशः, अत्ययः, टर्मिनेशन्, सीमा, चरमं। So Vedanta, so that Anta is the pinnacle, Charama of the Vedas. Antyam इत्येतेषु भिन्नेषु अर्थेषु अन्त इति शब्दस्य प्रयोगः भवति। सो वनान्त, दिनान्त, वेदान्त, युगान्त इति भिन्नानि उदाहरणानि।
अत्र मेदिनीकोशे के अर्थाः उच्यन्ते? अन्तं स्वरूपे, ओन् रूपं, स्वस्य रूपम् इत्यस्मिन् अर्थे अपि अन्तं शब्दः प्रयुज्यते। अन्तं स्वरूपे, नाशे, शेषे, अवशिष्टम्, अन्तिके, अन्तिक इत्युक्ते समीपं, समीपे इत्येतेषु भिन्नेषु अर्थेषु अन्त इति शब्दः संस्कृतवाङ्मये प्राचुर्येण प्रयुक्तः दृश्यते। कानिचन उदाहरणानि वदामि। स्वरूपे, सो ओन् फॉर्मेट्, ओन् स्ट्रक्चर्, रूपम् इत्यस्मिन् अर्थे शिशुपालवधे वसंत ऋतोः वर्णनस्य समये माघः अत्र वदति मृदुलतान्तलतान्तमलोकयत् स सुरभि सुरभिं सुमनोभरैः. So this is a very beautiful line. It has a yamak alankara. Surabhi, surabhi is repeated. So latanta, latanta is repeated. So this is yamak alankara. Atra माघेन किं कृतमस्ति, कथं वर्णनं कृतमस्ति? लतान्त. So this second latanta word, लतायाः स्वरूपम्, अन्त इति शब्दः स्वरूपम् इत्यस्मिन् अर्थे अत्र प्रयुक्तः अस्ति। लतायाः स्वरूपम्, कीदृशं स्वरूपम् अस्ति? So this first word latanta is actually not a valid word. This la goes with mrudu. So mrudul iti kashchana prathamaha shabdaha. Mrudul ityukte komalam. The second word is tant. So how are these latas? Mrudul, they are soft, they are komal, and they are well spread out. So mrudula tanta latantam tadrusham swarupam alokayat saha इति अत्र आशयः. अतः अत्र अस्यां पंक्तौ स्वरूपम् इत्यस्मिन् अर्थे अयं शब्दः अन्त इति शब्दः प्रयुक्तः अस्ति. नाशः इत्यस्मिन् अर्थे अपि बहूनि उदाहरणानि सन्ति. वैरस्य अन्तं गमिष्यामि इति रामायणे. सो वैरस्य नाशं करोमि इति अर्थः. अन्तिक, क्लोज बाय, समीप इत्यस्मिन् अर्थे अपि अयं शब्दः प्रयुज्यते. सुद्युम्नः तु अन्तपालेभ्यः श्रुत्वा लिखितमागतम्. सो अन्तपाल, अन्त इत्युक्ते समीपं. सो प्रकोष्ठः अस्ति, तस्य प्रकोष्ठस्य समीपे किं वर्तते इति चेत् द्वारं वर्तते. नेक्स्ट टू दैट प्रकोष्ठ is the door of that prakoshta, basically a seema, a boundary of that prakoshta, and just outside that boundary are the dwara rakshakas, dwarapal standing over there. So they are referred as antapala. अन्तपाल इत्युक्ते समीपे एव ते सन्ति, अतः अन्तपालाः इति तेषां नाम दीयते. सुद्युम्नः अन्तपालेभ्यः श्रुत्वा, so he heard something from the antapalas. So the context is not important. antapala iti shabdah atra ant ityasya समीपे इति प्रयोगं दर्शयति. अनेन प्रकारेण मया अत्र त्रीणि एव उदाहरणानि निर्दिष्टानि वर्तन्ते. बहूनि भिन्नानाम् अर्थानाम् उदाहरणानि अवश्यं युष्माभिः अपि द्रष्टुं शक्यन्ते. तत्र अन्त इति शब्दः अवयवः, अ पार्ट इत्यस्मिन् अर्थे अपि प्रयुज्यते इति हैमव्याकरणे तस्य निर्देशः कृतः अस्ति. यथा अनेकान्ताः अनुबन्धाः, व्याकरणस्य काचित् परिभाषा इयम्. अनेकान्ताः, तत्र अन्त इति अवयव इत्यस्मिन् अर्थे प्रयुज्यते. अनुबन्धाः मूलस्य प्रत्ययस्य अवयवरूपेण न स्वीक्रियन्ते, भिन्नरूपेण स्वीक्रियन्ते इति तस्याः परिभाषायाः सामान्यः अर्थः. अतः अनेकान्ताः अत्र अन्त इति शब्दः अवयवरूपेण स्वीक्रियते. अतः अन्त इति अकारान्त शब्दः, तस्य भिन्नाः अर्थाः, मरणं, नाशः, सीमा, स्वरूपम् इति भिन्नाः अर्थाः सन्ति, परन्तु मध्ये इति अर्थः नास्ति. अन्तर् इति रेफान्तं यदव्ययं तस्य मध्ये इति अर्थः अस्ति. अन्त इत्यस्य तु एण्ड् इत्येतादृशाः भिन्नाः अर्थाः वर्तन्ते. अतः मध्यः नो चेत् अन्तर्भागः
अस्मिन् अर्थे अन्त इति अकारान्तः शब्दः न प्रयोक्तव्यः, वनस्य मध्ये आगच्छ इति वक्तुमिच्छामश्चेत् वनस्य अन्ते आगच्छ इति न वक्तव्यम्. So anta means end, the person will go at the end of the forest. So वनस्य अन्तः आगच्छ इति वक्तव्यम्. अतः वनस्य अन्तः आगच्छ तथा च वनस्य अन्ते आगच्छ इत्येतयोः वाक्ययोः कः अर्थभेदः इति चेत् अन्तः इत्युक्ते मध्ये, अन्त्ये इत्युक्ते तु सीमायां, चरमे, अन्त्ये इति आशयः. अनेन प्रकारेण अस्मिन् लेखे बहवः विषयाः प्रतिपादिताः सन्ति. अन्तर् इति शब्दं स्वीकृत्य तस्मिन् सन्दर्भे केचन विषयाः, तदनन्तरम् अन्त इति अकारान्तं शब्दं स्वीकृत्य तस्य अर्थाः, उदाहरणानि इति सर्वम् अत्र अस्मिन् पाठे प्रतिपादितं वर्तते. अत्रैव भवतां पुस्तके विद्यमानस्य 4,200तमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 5,200तमः पाठः द्वय इति शब्दं स्वीकृत्य तस्य शब्दस्य व्युत्पत्तिं, तस्य शब्दस्य भिन्नाः प्रयोगाः के इत्यस्मिन् विषये किञ्चित् स्पष्टीकरोति. तत्र द्वय इति शब्दः मूलरूपेण कथं सिद्ध्यति इति चेत् द्वौ अवयवौ अस्य, one which has two components, twofold of two kinds, इत्यस्मिन् अर्थे द्वि शब्दात् तयप् इति प्रत्ययः भवति, तस्य अग्रे अयच् इति आदेशः भवति. अनेन प्रकारेण द्वय इति शब्दः सिद्ध्यति. मया अत्र सर्वाणि सूत्राणि अपि निर्दिष्टानि सन्ति. सूत्राणाम् अध्ययनं पुस्तके नास्ति, अतः नैव आवश्यकं, परन्तु यैः छात्रैः सूत्राणाम् अपि अध्ययनम् इष्यते तेषां कृते अत्र सूत्राणि स्थापितानि वर्तन्ते. तत्र द्वि इति शब्दात् तयप् प्रत्ययः, तस्य द्वित्रिभ्यां तयस्य अयज्वा इत्यनेन अयच् आदेशे कृते द्वय इति शब्दः सिद्ध्यति. द्वौ अवयवौ यस्य समूहस्य, टू फोल्ड ऑफ टू पार्ट्स ऑफ टू टाइप्स ऑफ टू काइंड्स इति अर्थः. एवमेव त्रयम् इति शब्दः अपि अस्ति. सो फलद्वयम्, मुनित्रयम्, बहु प्रचलिताः शब्दाः षष्ठी तत्पुरुष समासेन प्रयुज्यन्ते. फलद्वयम् इत्युक्ते फलयोः द्वयं, षष्ठी समासः अस्ति. मुनित्रयम् इत्युक्ते मुनीनां त्रयं, षष्ठी समासः अस्ति. अतः द्वयम् इति उत्तरपदरूपेण यत्र वर्तते तत्र षष्ठी तत्पुरुष समासेन तस्य विग्रहः करणीयः. मुनीनां त्रयम् इति मुनित्रयं, फलयोः द्वयम् इति फलद्वयम् इत्येतम्. परन्तु पृथग् रूपेण अपि प्रयोगः अवश्यं भवितुम् अर्हति. तय प्रत्ययान्त शब्दाः द्वय, त्रय, चतुष्टय केवलं समासे एव प्रयोक्तव्याः इति न नियमः. पार्थक्येन अपि तेषां प्रयोगः सम्भवति. द्वयं फलम् इति वक्तुं शक्यते. द्वयोः फलयोः समूहः इत्येव आशयः. अतः फलद्वयम् इति वदामः, द्वयं फलम् इति वदामः, उभयोः अपि समानः एव अर्थः. स्त्रीत्वे विवक्षिते, इफ यू वांट टू क्रिएट अ फेमिनाइन फॉर्म, तर्हि किं भवति इति चेत् टिड्ढाणे इत्यस्मिन् सूत्रे तयप् इति तत्र प्रत्ययस्य निर्देशः कृतः अस्ति. अतः तयप् इति प्रत्ययेन ये शब्दाः सिद्ध्यन्ति तेषां कृते स्त्रीत्वे विवक्षिते नीप् इति प्रत्ययः भवति. अतः द्वय प्लस नीप् द्वयी इति तत्र शब्दः सिद्ध्यति. प्रसिद्धं सुभाषितं सर्वैः ज्ञायते, कुसुमस्तबकस्यैव द्वयी वृत्तिर्मनस्विनः, मनीषिणः इत्यपि पाठभेदः अस्ति. मूर्ध्नि वा सर्वलोकस्य विशीर्येत वनेथवा. So manasvi people, their vritti, their attitudes of two types. Either they will rule the world or they won't care about anything and they will spend their life all alone in a forest, oblivious to everything, away from everything. Iti atra आशयः. एतदुक्त्वा अनन्तरं युष्माकं पुस्तके द्वय इति शब्दस्य सर्वनामसंज्ञायाः विषये किञ्चित् प्रतिपादितं वर्तते.
प्रायेण बहुभिः छात्रैः सर्वनामसंज्ञायाः अध्ययनं कृतमेव स्यात्, अतः इदं सूत्रं तु सुपरिचितमेव भवेत्। प्रथमचरमतयाल्पार्धकतिपयनेमाश्च इति प्रथमाध्यायस्य प्रथमे पादे विद्यमानेन अनेन सूत्रेण तत्र तय इति शब्दः अस्ति, अतः जस् प्रत्यये परे प्रथमा बहुवचनस्य रूपसिद्धौ अनेन सूत्रेण द्वय त्रय एते सर्वे शब्दाः विकल्पेन सर्वनामसंज्ञकाः भवन्ति। अतः द्वये मासाः सर्वनामसंज्ञा भवति चेत् जसः शी इत्यनेन शी आदेशे कृते अग्रे सर्वे पूर्वे एवमेव द्वये मासाः इति भवति, नो चेत् द्वयाः मासाः इति अपि भवितुम् अर्हति। उभयथा विकल्पेन सर्वनामसंज्ञा भवति, अतः सर्वनामसंज्ञायां सत्यां द्वये मासाः, तस्याः अभावे द्वयाः मासाः इति उभयथा प्रयोगः साधु। अत एव माघेन शिशुपालवधे द्वये अपि अमुच्यन्त विनीतमार्गाः इति प्रयोगः कृतः अस्ति। तत्र मल्लिनाथस्य स्पष्टीकरणे अपि प्रथमचरम इत्यादिना जसि विभाषया सर्वनामसंज्ञा, अतः द्वये विनीतमार्गाः। वस्तुतस्तु द्वयाः विनीतमार्गाः इति भवेत्, परन्तु विकल्पेन सर्वनामसंज्ञा भवति, अतः द्वये विनीतमार्गाः। So two types of roads which are bent down. Very beautiful shloka actually, but out of our scope. तत्र द्वये विनीतमार्गाः इत्युक्ते द्विरूपाः विनीतमार्गाः, पङ्कविरहिता मार्गाः. So the roads which are smooth, straight and so on. तथा च सदाचारस्य मार्गाः, कलङ्कविरहिता जीवनमार्गाः इति अपि आशयः अस्ति। अतः जनैः अमुच्यन्त न अमुच्यन्त, जनैः न अमुच्यन्त, people did not leave two types of roads, विनीतमार्गाः द्वये अपि, द्वयोः अपि मार्गयोः प्रकारयोः अत्र विनीतमार्गाः इति उदाहरणम् इति वर्णनं कृतम् अस्ति। अत्र व्याकरणविशेषः कः इति चेत् द्वये इति जस् प्रत्यये परे विकल्पेन या सर्वनामसंज्ञा भवति तस्याः प्रयोगः अत्र दृश्यते। सर्वनामसंज्ञायां सत्यायां द्वये इति रूपं सिद्ध्यति। इदानीं किं स्मर्तव्यमिति चेत् केवलं जसि एव तत्र सर्वनामसंज्ञा अस्ति, अन्येषु प्रत्ययेषु परेषु तत्र सर्वनामसंज्ञा नास्ति। अतः षष्ठी बहुवचनस्य रूपं पश्यामश्चेत् सर्वनामसंज्ञकशब्दानां विषये तु सर्वेषाम् इति भवति। आमि सर्वनाम्नः सुट् इति सुडागमे कृते रूपं सिद्ध्यति। अन्येषां शब्दानां तु ह्रस्वनद्यापो नुट् इति नुडागमे कृते बालानां रामाणाम् इति नाम्नाम् इति भवति। अतः द्वय इति शब्दस्य विषये षष्ठी बहुवचने तु सर्वनामसंज्ञा नास्ति, अतः तत्र द्वयानाम् इति रूपं भवेत्, द्वयेषाम् इति रूपं न भवेत् इति अत्र माघस्यैव एकस्मिन् श्लोके कश्चन दोषः दृश्यते। द्वय इति शब्दः केवलं जस् प्रत्यये परे एव सर्वनामसंज्ञकः भवति, आम् इति षष्ठी बहुवचनस्य प्रत्यये परे न, अतः द्वय इति शब्दस्य षष्ठी बहुवचने द्वयानाम् इत्येव रूपं भवति, द्वयेषाम् इति रूपं न भवति। अयम् अपपाठः, माघेन कृतः दोषः इत्येव अत्र पंडिताः मन्यन्ते। तत्र वस्तुतः मल्लिनाथेन एतादृशं किमपि नोक्तं। मल्लिनाथेन द्वयेषाम् इत्युक्ते उभयेषां, he just took it as a literal valid word, अनेनैव प्रकारेण अर्थः दत्तः अस्ति, परन्तु अत्र द्वयेषाम् इति रूपस्य साधुत्वं कथं ज्ञापनीयम् इति प्रश्नः। वस्तुतः सर्वनामसंज्ञकः नैव अयं शब्दः, षष्ठी बहुवचनस्य प्रत्यये परे सर्वनामसंज्ञा नैव भवति, अतः द्वयानाम् इत्येव तत्र रूपं भवति इति वैयाकरणानाम् आशयः। इति सति, now this is where the interesting part starts. As grammarians, our job is to twist and turn these rules so that prayogas done by scholar are justified. So tatra
Durghatavruttau, one of the beautiful grantha. We have studied parts of this in Bhashapaka 2 also. Sharanadevena virachitayam Durghatavruttau Vibhasha jasi ityasmin sutre द्वयेषाम् इति शब्दस्य कथञ्चित् साधुत्वं ज्ञापितम् अस्ति. So तत्र शरणदेवः किं ब्रूते? कथं व्यथां द्वयेषामपि मेदिनीभूताम् इति माघः. तत्र अस्मिन् परिच्छेदे तेन द्वयोः प्रकारयोः समाधानं दत्तमस्ति. सर्वप्रथमं तु सः किं वदति? विभाषाजसि इति पूर्वमेव विद्यमानं सूत्रं 1132 इति विभाषाजसि 1132 प्रथमचरमतया अल्पार्ध. विभाषाजसि इत्यस्मिन् सूत्रे विद्यमानः विभाषा इति शब्दः व्यवस्थितविभाषारूपेण अग्रिमसूत्रे अपि स्वीक्रियते. अनुवृत्तिरूपेण स्वीकृत्य तस्य व्यवस्थितविभाषारूपेण ग्रहणं भवति. व्यवस्थितविभाषा इत्युक्ते whatever has been told, beyond that it happens at some places. It's a vague meaning. We will not go in the grammatical details of it. व्यवस्थां स्पष्टीकर्तुं ज्ञापयितुं या विभाषा दीयते तस्याः नाम व्यवस्थितविभाषा. अतः सः शब्दः अत्र व्यवस्थितविभाषारूपेण स्वीक्रियते. इत्युक्ते जस् प्रत्यये परे विकल्पेन भवति, कुत्रचित् अन्यत्र अपि विकल्पेन भवति. So व्यवस्थितविभाषा means some other places also optionally. अतः कुत्रचित् अन्यत्रापि विकल्पेन भवति, तत् प्रयोगं दृष्ट्वा षष्ठी बहुवचने विकल्पेन भवति इति अर्थः तत्र स्वीक्रियते. अतः तत्र शरणदेवेन किमुच्यते? द्वयशब्दस्य जसि एव सर्वनामता अस्ति इति प्रश्नः इति दोषः. तर्हि तत्र किं स्पष्टीकरणं? व्यवस्थितविभाषया अन्यत्र अपि इष्यते. In the Shashti Bahuvachana form also, it is okay to take, because a scholar like Magha has done such a prayoga. Tatra dvitiyam spashtikaranam, that's even mind blowing. So tatra dvitiyam kim spashtikaranam tena dattamasti iti cheta, dvayesham iti shabdaha dvaya ityasya rupam nasti eva iti saha vadati. Tarhi tatra dvayesha iti shakaranta shabdaha kasyana asti. Just like the way marut becomes marutam, vach becomes vacham, dvayesh becomes dvayesham. So dvayesh iti shakaranta shabdaha tatra asti, tasya shashti bahuvachanasya rupam. Iti asti chet dvayesh iti shabdasya kaha arthaha iti chet, one that goes by the name of having two types, same as dvaya. परंतु तत्र अर्थः कथं दीयते? One that goes by the name of having two parts, two types, two-fold nature इति अर्थः. कथम् अयं शब्दः सिद्ध्यति? तत्र इष इति धातुः स्वीक्रियते. So ish is a dhatu. This dhatu is used in multiple ways. इष गतौ इत्यस्मिन् अर्थे अयं धातुः प्रयुज्यते. इष इच्छायाम इत्यस्मिन् अर्थे धातु प्रयुज्यते. अतः द्वयम एषति, so goes by two-fold nature or goes by having two types. No chet isha ichchayam, so expects two components inside it. So dvayam ichchati, expects two components inside it. No chet dvayam eshati, goes by the name of two components. कमपि शब्दं कमपि विषयं कामपि पद्धतिं स्वीकृत्य तत्र क्विप् प्रत्ययः क्रियते. So you have dvaya plus isha. You can use either of the isha dhatus. Both of them make sense. Plus क्विप द्वयेश इति शब्दः सिद्ध्यति. क्विप् अत्र कर्तृर्थे प्रयुज्यते. अतः द्वय plus isha means the one who goes by name of two parts, or the one who expects two components inside it. So dvayam eshati, dvayam ichchati इत्यस्मिन् अर्थे द्वयेश इति शब्दः स्वीक्रियते. तस्य षष्ठी बहुवचनम्. अतः अत्र वाचस्पत्यम् इत्यस्मिन् ग्रन्थे अपि इदमेव विवरणं दत्तमस्ति. केषाञ्चन मतेन असाधु व्यथां द्वयेषाम् अपि मेदिनीभृताम् इति माघे द्वयेषाम् इति केषाञ्चन मतेन असाधु, अन्येषां मतेन तु द्वयम् इत्युक्ते द्वित्वं
इच्छन्ति इष इति धातोः क्विप् प्रत्यये कृते तत्र द्वयेष् इति शब्दं कृत्वा तेषाम् इति तत्र समर्थनं कृतम् अस्ति. So this is the pinnacle. This is where the real intelligence, brilliance, beauty of the grammar as a subject comes handy. Given a word used by a well-known poet, how can you twist and turn the rules of the language to fit that word in the system of grammar or in the system of language? अनेन प्रकारेण अत्र अस्मिन् लेखे द्वय इति शब्दं स्वीकृत्य तस्य व्युत्पत्तिः, तस्य सर्वनामसंज्ञा, तदनन्तरं षष्ठी बहुवचने तस्य द्वयेषाम् इति यः प्रयोगः क्रियते तस्य साधुत्वज्ञापनम् इति सर्वे विषयाः प्रोक्ताः वर्तन्ते. अत्रैव भवतां पुस्तके विद्यमानस्य 5,200तमस्य पाठस्य अध्ययनं समाप्तम्. There is a question over here. Of course, I was expecting this question. द्वये मासाः द्वयाः मासाः इति बहुवचने कथं प्रयोगः भवितुम् अर्हति इति प्रश्नः. सो वेरी वैलिड क्वेश्चन. तत्र इतोपि शास्त्रविषयः अस्ति, भवतां पुस्तके नास्ति, अतः मयापि न उक्तः. तत्र वस्तुतः द्वय इति शब्दः सामान्यरूपेण एकवचने प्रयुज्यते, नो चेत् बहुवचने प्रयुज्यते. तत्र एकवचनस्य प्रयोगे बहुवचनस्य प्रयोगे च अर्थे कश्चन सूक्ष्मः भेदः अस्ति. This is very similar to the ubhaya word, which can be used in ekvachana or bahuvachana. So there are technical terms like udbhutavayava and anudbhutavayava. So ekavachane yatra prayogaha kriyate, tatra avayavasya nirdeshaha pruthagrupeena nasti. So you just say dvayam phalam, which basically means a samuha containing two phalas. You are not individually pointing out at each phala separately. बहुवचने यत्र प्रयोगः क्रियते तत्र इंडिविजुअल एंटिटी गेट्स पॉइंटेड आउट सेपरेटली. सो द्वये देवमनुष्याः, द्वये मासाः इत्युक्ते एकस्मिन् गणे विद्यमानाः मासाः अपरस्मिन् गणे विद्यमानाः मासाः इति तत्र प्रयोगः. अतः द्वये विनीतमार्गाः इत्युक्ते देयर इज अ स्पेसिफिक मेंशन, एकस्मिन् गणे विद्यमानाः पङ्कविरहिताः मार्गाः अपरस्मिन् गणे विद्यमानाः सदाचारस्य मार्गाः. When there is an individual reference to each of the entity, you use a bahuvachanam. So this is called udbhutavayavaha nirdeshaha. When there is no reference to an individual entity, just dvayam phalam, you are not referencing individual fruits. First is same as another. So dvayam phalam tatra ekavachanasya prayogaha kriyate. Anena prakarena bahuvachane api ayam prayogaha sadhutvam prapnoti. If you want to learn more about this, go to the sutram sarvadini sarvanamani and search for the word ubhaya. And I have explained this. Ekavachane ubhaya shabdaha, bahuvachane ubhaya shabdaha. Ubhaya is also derived exactly in the same way by using the tayap pratyaya. Whatever description goes for the ubhaya word also goes for the dvaya word. So feel free to read and understand this. तत्र अन्तिक तथा नाश तथा स्वरूप इत्यस्मिन् विषये प्रश्नः अस्ति. सो तत्र प्रश्नः अस्ति, हाउ कैन द वर्ड अन्तिक एंड नाश मीन वन एंड द सेम थिंग? सो दे डोंट मीन वन एंड द सेम थिंग. दैट इज व्हाट द पॉइंट इज ओवर हियर. अन्त इति शब्दः बहुषु अर्थेषु प्रयुज्यते. So a word can be used in multiple meanings which are unrelated. So my favorite example that I always give is Hari. Hari means Lord Vishnu. Hari also means monkey. So unrelated meanings given to the same word. In the same way, anta iti shabdaha swarupam iti ekasmin arthe prayujyate. Nasha iti dvitiye arthe prayujyate. Antika, somebody wants to look at the derivation of antika. So let's take a look at the kosha. So antika ityatra ठन इति प्रत्ययेन अंत इत्यस्मात् शब्दात् ठन इति प्रत्ययेन तस्य निर्माणं भवति. सो निकटम इति शब्दः अन्तः सामीप्येन विद्यते. अन्तः इत्युक्ते सामीप्यं, तेन विद्यते, सः अन्तिकः. सो अन्त इति शब्दः सामीप्यम् इत्यस्मिन् अर्थे प्रयुज्यते. तस्मात् शब्दात् एव अन्तिक इति अपि शब्दः सिद्ध्यति.
So summarizing, there is no relation between Swarupa and Nasha and Antika. They are basically different meanings of the same word. So there is one more comment on this particular. Let me just take that comment. Very beautiful. So we talked about antar, which is a half r, and we also talked about anta. There is no r over there. And then there is another word which is antara, which is a full r. So there are actually three different words. There is antar, which is half r. There is anta, which doesn't have a r. And there is a antara, which is a full r, which is used in the sutram antaram bahiryogopasamvyanayo. So asmin sutre antara is a full r. That's our immediate next topic. So chapter number 206, with which we will start next week, is exactly about antara word. So I could have combined them, but in this class I have decided to keep the same set of, same sequence of lessons. So we took 204 and 205 in today's class. अग्रिम सप्ताहे 206 तत्र अंतर इति शब्दस्य अध्ययनं कुर्मः. So there the meaning of the word antar will be clear. Three different words: antar, anta, and antara. Now that we have only one class a week, please make sure to revise the material before coming to the next class. We are not in a hurry. We can take things even slowly. Again, just a couple of concluding comments. Live attendance is optional. You do not need to be present in the class. The videos, I mean, of course, if you are there, you get a chance to, ask questions and I can answer your questions right away. But otherwise, you can always watch the recordings. Recordings will be available in 2 or 3 days. I cannot promise like within a day or so. Recordings will be available in 2 or 3 days. You can watch the recordings. You can always ask questions either personally to me over WhatsApp or in the group. Either way is okay. So there are no questions over here. Atah samapayamaha. So thank you once again for joining. I am as excited as you are because lots of topics in this book are very phenomenal, and lots of new information can also be given in these particular contexts. So पुनः अग्रिम सप्ताहे अस्मिन् एव समये पुनर्मिलामः. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्.